अभिवादये अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। रक्षाक्षेत्रे भारतस्य विशेषोपलब्धिः। लेजर इत्याख्येन विकिरणगता प्रविधिना ड्रोन प्रक्षेपणी इत्यादीनां विध्वंसस्य अवाप्ता क्षमता राष्ट्रेण। एतत् क्षमता संयुतेषु राष्ट्रेषु एकतमं जातं भारतम्। संविधान निर्मातुः बाबा साहेब भीमराव अम्बेडकर वर्यस्य जन्मजयन्ती अद्य। निखिले अपि देशे सोत्साहम् अनुष्ठीयन्ते अनेके कार्यक्रमाः। राष्ट्रपत्युपराष्ट्रपति प्रधानमन्त्रिणः प्रेरणास्थले श्रद्धाञ्जलिं तस्मै समर्पयेयुः। अद्य हरियाणा राज्यस्य प्रवासे स्यात् प्रधानमन्त्री नरेन्द्र मोदी। हिसार विमानपत्तनतः अयोध्यार्थं गम्यमानं प्रथमोड्डयनं प्रवर्तयेदसौ। यमुनानगरे अनेक विकासपरियोजनाः अपि असौ आरभेत। दिल्ल्याम् आयोज्यमानस्य फोरेन्सिक् साइन्स् समिट् इत्याख्यस्य शिखरसम्मेलनविशेषस्य उद्घाटनं कुर्यात् गृहमन्त्री अमित शाहः। विशिष्टप्रविधिजातम् अभ्यन्तरजालसुरक्षां च समेत्य सम्बद्धक्षेत्राणां विशेषज्ञाः आह्वानसमाधानविषये अत्र कुर्युः चर्चाम्। अथ पश्चिमबङ्गालराज्ये हिंसया दुष्प्रभावितात् मुर्शिदाबाद जनपदात् पलायिताः केचन जनाः मालदाक्षेत्रे गृहीतवन्तः शरणं। साहाय्यसामग्रीवितरणार्थं राज्यपालीय हस्तक्षेपानुरोधः। पीडिताः अद्य कुर्युः भाजपा प्रदेशाध्यक्षेण सह मेलनम्। साम्प्रतं वार्ताः विस्तृतीकृताः। रक्षाक्षेत्रे भारतेन विशेषोपलब्धिः अर्जिता अस्ति। 30 किलोवाट् मितेन लेजर इत्याख्येन विकिरणगता प्रविधिना ड्रोन प्रक्षेपणी इत्यादीनां विध्वंसस्य क्षमता एवं भारतेन समर्जिता अस्ति। एतत् क्षमता संयुतेषु राष्ट्रेषु भारतम् एकतमं जातमस्ति। अन्येषु राष्ट्रेषु तावत् संयुक्तराज्य अमेरिका रशिया चीनदेशाः सन्ति। ध्यातव्यमस्ति यत् रक्षानुसन्धानविकाससङ्घटनेन आयुधविशेषः एषः विकसितः साफल्येन प्रदर्शितः च अस्ति इति। संविधान निर्मातुः बाबा साहेब भीमराव अम्बेडकर वर्यस्य जन्मजयन्ती अद्य अस्ति। निखिले अपि देशे सोत्साहं श्रद्धं च अनुष्ठीयन्ते अनेके कार्यक्रमाः। एतदेव आलक्ष्य राष्ट्रपत्युपराष्ट्रपति प्रधानमन्त्रिणः प्रेरणास्थलं सम्प्राप्य तस्मै भारतरत्नोपाधिविभूषिताय डॉ भीमराव अम्बेडकर वर्याय श्रद्धाञ्जलिं समर्पयेयुः। प्रधानमंत्री नरेन्द्र मोदी अद्य हरियाणा राज्यस्य यात्रां विधास्यति। प्रधानमंत्री सञ्चारतन्त्रपटले प्रख्यापितवान् यत् अम्बेडकर जयन्ती दिनं हरियाणा राज्यस्य विकासयात्रायै समर्पितं स्यात्। प्रधानमंत्री हिसार अयोध्या मार्ग मध्ये वायुयानयात्रायाः शुभारम्भम् अथ वायुपत्तनस्य नवभवनस्य च शिलान्यासं कुर्यात्। मध्याह्नात् पश्चात् प्रधानमंत्री नरेन्द्र मोदी यमुनानगरे अनेकासां विकासपरियोजनानाम् उपहारं नागरिकेभ्यः प्रयच्छेत्। प्रधानमंत्री यमुनानगरे ततः विशालं जनसमूहमपि सम्बोधयेत्। अशेषे हि देशे रेलयानसेवायाः उत्कृष्टतायै केन्द्रप्रशासनं प्रतिबद्धमस्ति। रेलयानसंयोजकतायाः विस्तारणार्थं मोदीप्रशासनेन अनेके विशेषप्रयासाः तावत् विधीयमानाः सन्ति। एतस्मिन् क्रमे एव रेलमन्त्री अश्विनी वैष्णवः भीमराव अम्बेडकर वर्यस्य जन्मजयन्तीम् उपलक्ष्य तावत् गतदिने एव आभासीयमाध्यमेन भारत गौरव रेलयानं हरितपताका प्रदर्शनपुरस्सरं प्रवर्तितवान्। एतस्मिन् अवसरे लोकसभाध्यक्षः ओम बिड़लाः, मध्यप्रदेशस्य मुख्यमन्त्री डॉ मोहन यादवः, अन्ये च अनेके गणमान्याः समुपस्थिताः आसन्। कार्यक्रमान्तर्गतम् अश्विनी वैष्णव भविष्यगतपरियोजनाः आलक्ष्य स्वीयविचारान् प्रकटितवान्। महान पुरुष बाबा साहेब श्री भीमराव अंबेडकर जी, उनकी जन्मभूमि से जो पुण्य भूमि है वहाँ से एक गाड़ी स्टार्ट की गई है, जिससे कि दिल्ली से अंबेडकर नगर के कनेक्टिविटी को बहुत अच्छे से सुचारू रूप से चला सके। ये गाड़ी उज्जैन होते हुए जाएंगी। साथ ही साथ जो उद्योग नगरी इंदौर है
उसकी कनेक्टिविटी इससे बढ़ेगी, और शिक्षा नगरी कोटा है और उद्योग नगरी कोटा है, उसकी कनेक्टिविटी भी बहुत अच्छी बढ़ेगी। पश्चिमबङ्गालराज्ये मुर्शिदाबादजनपदे जायमानां हिंसामालक्ष्य उत्तरप्रदेशस्य मुख्यमन्त्री टीएमसी इत्येतत् दलम् आक्षेपन् प्रोक्तवान् यत् सम्प्रति वक्फ संशोधनविधेयकं संसदा पारितम् एतद्विरुध्य अनेकत्र हिंसा दरीदृश्यते। असौ प्रोक्तवान् यत् पश्चिमबङ्गालराज्यस्य मुर्शिदाबादे तावत् 3 जनाः मारिताः। वस्तुतः एतत् सर्वं सनातनधर्मावलम्बनं विरुध्य एव प्रवर्त्यते। जिस देश में वक्फ के नाम पर लाखों एकड़ लैंड कब्जे की गई है और उनके पास कोई कागज नहीं, कोई राजस्व रिकॉर्ड नहीं, और राजस्व रिकॉर्ड नहीं तो सभी को वापस लेने की कार्रवाई जब इस संशोधन विधेयक संसद में पारित हुआ है और अब इस पर कार्रवाई हो रही है तो इसके लिए हिंसा भड़काई जा रही है। हिंसा में आपने देखा होगा कब पश्चिमी बंगाल में मुर्शिदाबाद 3 हिंदुओं की निर्मम हत्या हुई, उनके घरों से खींच करके उनकी हत्या हुई। और ये सब कौन है? ये सभी वही दलित हैं, वही वंचित हैं, वही गरीब हिंदू हैं। वक्फ संशोधन विधिं विरुध्य हिंसायाः पश्चात् पश्चिमबङ्गालस्य मुर्शिदाबादजनपदे हिन्दुजनानां पलायनं प्रारब्धमस्ति। साम्प्रतं यावत् 400 जनाः ततः पलायिताः अपि। भाजपादलस्य नेतारः मुर्शिदाबादजनपदे आगामि विधानसभानिर्वाचनं शासनान्तर्गतं भवेदिति वक्तव्यं प्रदत्तवन्तः। एतदनन्तरं भाजपानेता शुभेन्दु अधिकारी इत्यसौ तावत् मुर्शिदाबादजनपदे हिन्दुजनानां साहाय्यार्थं राज्यपालः CV आनंद बोसः तावत् अनुरुद्धः। भारतीय जनता पार्टी इत्येतस्य दलस्य प्रवक्ता डॉक्टर सैयद जफर इस्लाम इत्यसौ उक्तवान् यत् संयुक्तराज्य अमेरिकीयेन राष्ट्रपतिना ट्रम्प इत्येतेन ख्यापितस्य वाणिज्यिककराधृतस्य जागतिकविषमपरिदृश्यस्य क्रमे अपि भारतं दृढतरस्थित्यामस्ति इति। तेन एतदर्थं केन्द्रस्थं मोदीप्रशासनं प्रशंसितम्, अथ निरूपितं यत् एतेन सिद्ध्यति यत् मोदीप्रशासनगताः आर्थिकनीतयः वस्तुतः दृढाः दूरगामिन्यः च इति। जो पॉलिसी डिसीजन आदरणीय प्रधानमंत्री जी ने जो लिया है उससे देश की अर्थव्यवस्था मजबूत है, सेल्फ रिलायंट है, और जो ग्लोबल जो नर्वसनेस है उसका बहुत लिमिटेड इम्पैक्ट देश की अर्थव्यवस्था को होगा। आज अगर हम देखते हैं जो आंकड़े आते हैं उस आंकड़ों में देखिए, हाई फ्रीक्वेंसी डेटा में देखिए तो हर तरह की, चाहे GST कलेक्शन हो, चाहे पावर कंजम्पशन हो, चाहे और जितने भी आंकड़े देखिए जो हाई फ्रीक्वेंसी डेटा जो बताते हैं कि अर्थव्यवस्था कैसे चल रही है, उससे समझ में आता है कि ग्रोथ मोमेंटम है, ग्रोथ एक्टिविटीज़ है, कैपेक्स सरकार का अच्छा हो रहा है, और उस पूरे इसमें जो है जो इस समझ में आता है कि देश की अर्थव्यवस्था अच्छे मजबूत हाथों में पॉलिसी डिसीजन है। सेना प्रमुखः जनरल उपेन्द्र द्विवेदी इत्यसौ पश्चिमसीमावर्ति क्षेत्रेषु तत्परस्य भारतीयसेनायाः वज्राक्षकेन्द्रस्य सभ्रमणं समीक्षणं कृतवान्। असौ परिचालनसज्जतायाः समाकलनाय एतद् भ्रमणं तावत् अनुष्ठितमासीत्। एतदतिरिक्तं सः भूमिस्तरस्य विषयस्य सज्जतायाः प्रत्यक्षसूचनाः प्राप्तुम् अग्रे स्थानानि अपि तत्र तावत् गतवान्। सेनाप्रमुखेण भारतीयवायुसेनायाः सीमासुरक्षाबलस्य पञ्जाब पुलिस् इत्येतस्य च मध्ये सीमावर्तिषु तदन्तरवर्तिषु च क्षेत्रेषु सुरक्षादृष्ट्या साध्यमानां संगतिं समीक्ष्य सन्तोषः प्रकटितः। असौ सैनिकानाम् उच्चमनोबलसंयुतस्य समग्रसमर्पणपरस्य च व्यवहारस्य प्रशंसामपि अकरोत्। हैदराबादनगरस्य तेलंगाना एकेडमी फॉर स्किल एंड नॉलेज इत्यत्र वेव्स वैम इत्याख्यायाः प्रतियोगितायाः आयोजनम् अभवत्, यत्र शताधिकाः प्रतिभागिनः संस्थाः च उपस्थिताः। एतस्याः प्रतियोगितायाः आयोजनं मीडिया एंड एंटरटेनमेंट एसोसिएशन ऑफ इंडिया, तेलंगाना VFX, एनिमेशन एंड गेमिंग एसोसिएशन इत्येताभिः संस्थाभिः कृतम्।
महाराष्ट्रे जनसञ्चार मनोरञ्जन क्षेत्रार्थम् IICT इत्येतस्य किं वा भारतीय रचनात्मक प्रौद्योगिकी संस्थानम् इत्याख्यस्य विश्वस्तरीयस्य महत्त्वपूर्णसंस्थानस्य स्थापना विधास्यते। एतदर्थं महाराष्ट्रप्रशासनेन केन्द्रीय सूचना प्रसारण मन्त्रालयेन च एतत्सम्बद्धे सहमतिज्ञापनपत्रे हस्ताक्षरणं विहितम्। प्रौद्योगिकी प्रबन्धनक्षेत्रयोः IIT IIM इत्येतयोः संस्थानयोः यथा अस्तित्वं तथा एव IICT इत्येतस्य अपि उपस्थितिः बहुत्र स्यात् इति समुत्प्रेक्ष्यते। सूचनाप्रसारणमन्त्रिणः अश्विनी वैष्णवस्य अथ च महाराष्ट्रस्य मुख्यमन्त्रिणः देवेन्द्र फडणवीस इत्येतस्य च समुपस्थित्यां सहमतिज्ञापनप्रपत्रे हस्ताक्षरणम् एतज्जातम् इति अवधातव्यम्। के बिर्ला फाउंडेशन इत्याख्या हि संस्था साहित्य कला शिक्षा सामाजिक कार्येषु उत्कृष्ट प्रदर्शनपरान् जनान् सततमेव पुरस्करोति। साहित्य क्षेत्रे किं वा भाषा क्षेत्रे उत्कृष्ट लेखकाः एतद्द्वारा पुरस्क्रियन्ते। तावत् भाषा क्षेत्रे प्रदीयमानेषु पुरस्कारेषु सरस्वती सम्मान व्यास सम्मानादयः प्रामुख्यं भजन्ते। संस्कृत भाषायाः प्रसिद्धः विद्वान् महामहोपाध्यायः स्वामी भद्रेशदासः एतस्मिन् क्रमे सरस्वती सम्मानेन सत्कृतः अस्ति। तावत् के बिर्ला फाउंडेशन इत्येतस्य निदेशकः सुरेशः ऋतुपर्णः स्वामी भद्रेशदासवर्येण लिखितस्य स्वामिनारायण सिद्धान्त सुधा इत्याख्यस्य पुस्तकस्य विशेषतः प्रशंसामपि विहितवान्। सम्राट् विक्रमादित्यः तेन आरब्धा संवद्व्यवस्था किं वा देशस्य गौरवमयः इतिहासः इत्येतेषां समेषाम् अनुपमयोगदानं स्मर्तुं विशेषतः आधुनिकं समाजं स्मारयितुं च सम्राट् विक्रमादित्य इत्याख्यस्य विक्रमादित्यकेन्द्रितस्य महानाट्यस्य प्रस्तुतिः दिल्ल्यां रक्तदुर्गीये परिसरे परह्यः प्रभृति समारब्धा अस्ति। एतस्मिन् क्रमे मध्यप्रदेशस्य मुख्यमन्त्री डॉ मोहन यादवः विज्ञापितवान् यत् उज्जैन, इन्दौर, भोपाल, हैदराबाद, अयोध्या, आगरा, प्रयागराज इत्येतेषां नगराणां सभागारेषु एतस्य महानाट्यस्य प्रस्तुतिः पूर्वमेव जाता अस्ति। ध्यातव्यमस्ति यत् इदानीं यावत् जातेभ्यः 49 प्रस्तुतेभ्यः पश्चात् दिल्ली गता सम्बद्धा प्रस्तुतिः 50तमी अस्ति इति। एप्रिल मासस्य 12 दिनाङ्कतः नाम परह्यः प्रभृति आरब्धा 14 दिनाङ्कं यावत् नाम अद्य यावत् जायमाना प्रस्तुतिः एषा रक्तदुर्गीये परिसरे भवति इति ध्यातव्यं। यत्र सम्राजः विक्रमादित्यस्य सौवर्णकालिकस्य सुशासनस्य तदीयजीवनघटनानां च साक्षात् प्रस्तुतिः सर्वैः दृष्टिगता भवति। इंडियन प्रीमियर लीग इत्याख्यायां प्रथितायां क्रिकेट प्रतियोगितायां ह्यः अपि स्पर्धाद्वयं जातं। प्रथमस्पर्धायां रॉयल चैलेंजर्स बेंगलुरु इत्येतत् दलं राजस्थान रॉयल्स इत्येतत् दलं 9 स्तोभरक्षापुरस्सरं पराजितवत्। तत्र स्पर्धाक्रीडकरूपं सम्मानं फिल सॉल्ट इत्यसौ समार्जयत्। अथ द्वितीयायां स्पर्धायां मुम्बै इंडियन्स इत्येतेन दलेन डेल्ही कैपिटल्स इत्येतत् दलं रोमाञ्चकरीत्या 12 धावनाङ्कैः पराजितम्। एतस्यां हि स्पर्धायां स्पर्धाक्रीडकरूपेण सम्मानेन कर्ण शर्मा इत्यसौ तावत् सभाजितः जातः। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।